सत्यस्य अन्वेषणम् अस्माभिः क्रियते। ट्रूथ फाइंडिंग नाम सत्यस्य अन्वेषणं, सत्यान्वेषणम् इति शोधस्य अर्थः भवति। अतः भवन्तः यदा शोधकार्यं कुर्वन्ति तस्मिन् समये केन प्रकारेण पादटिप्पणीनां निर्माणं भवेत्, तत्र च इदानीं संगणकमाध्यमेन अस्माभिः स्वयमपि टङ्कयित्वा पादटिप्पणी निर्माणं कर्तुं शक्यते। तथा च इदानीन्तन आधुनिकी शैली का वर्तते, अंतर्राष्ट्रीय शैली, तस्मिन् विषये अपि प्रतिपादयामि। भवन्तः अत्र अवधानेन शृण्वन्तु। श्रूयते खलु? एवं एवं, सम्यक्। सभी को सुनाई दे रही है ना? बिल्कुल बिल्कुल ठीक से। हरि ओम। श्रूयते। प्रथमम् आरम्भं करोमि। एवम्। अत्र दृश्यते वा? एवं सम्यक् दृश्यते। स्क्रीन शेयर कुर्वन्ति वा? क्षणं क्षणम् इदानीं स्क्रीन शेयर भवन्तः कर्तुं न पारयन्ति। इदानीम् अनुमतिं ददामि। इदानीं कुर्वन्तु। इदानीं भवन्तः को होस्ट सन्ति, आदौ अनम्यूट कुर्वन्तु। इदानीं वदन्तु। स्क्रीन शेयर जायते जायते। सम्यक् दृश्यते। अत्र अस्माभिः यदा निर्माणं क्रियते तत्र के बिन्दवः अस्यां कक्षायां पाठ्यन्ते तस्य स्वरूपम् अत्र निरूपितं वर्तते। पादटिप्पण्यः व्युत्पत्ति संप्रत्ययश्च, मीनिंग एंड कॉन्सेप्ट ऑफ फुटनोट्स। पादटिप्पण्यः सार्थक्यं, रिलेवेंस ऑफ फुटनोट्स इति। पादटिप्पण्यः प्रकाराः, टाइप्स ऑफ फुटनोट्स इति। पादटिप्पणी निर्माणकर्मणे अवधेयांशाः इति, नाम कंसिडरेबल पॉइंट्स व्हाइल मेकिंग फुटनोट्स नंबरिंग इति। पादटिप्पण्यः अनुप्रयोगः, इम्प्लिकेशंस ऑफ फुटनोट्स इति। एवं अग्रे वयं पश्यामः। प्रथमः पादटिप्पणिः टिप् धातोः ल्युट् प्राप्ते निपि स्त्री प्रत्यये कृते टिप्पणी इति शब्दस्य निष्पत्तिः भवति। टिप्पणी शब्दः स्वल्प शब्दोक्ति विशिष्टार्थ अवबोधिका भवति, नाम लघु भवति तथापि विशिष्टार्थं बोधयति। अतएव टिप्पणी इति अस्माभिः उच्यते। अग्रे गच्छामः। तत्र हिंदी भाषायाम् अपि अत्र उट्टङ्कितम् अस्ति। शोध प्रबन्धस्य पृष्ठस्य उपरि यत् अस्माभिः उद्धरणं प्रस्तूयते तदेव पादटिप्पणी नाम्ना अवधीयते अथवा परिभाषयते। कदाचित् यः अध्येता भवति अथवा शोधार्थिनः भवन्ति तदा किं कुर्वन्ति, ते अन्ते अपि प्रयच्छन्ति पादटिप्पणी प्रारूपं। तत् सर्वथा उपयुक्तं न भवति, यतोहि फुटनोट इत्यस्य त्रिविध प्रारूपं यत् अस्ति तत् लोके प्रथितम् अस्ति। 3 प्रकार के फुटनोट का प्रारूप जो है आजकल अंतरराष्ट्रीय स्तर पे भी प्रसिद्ध है। उसमें आप देखेंगे आगे। अब जो हम ग्रंथ में उल्लिखित जो उद्धरण है उसका सूचना निर्देश पृष्ठ के निचले भाग में होने कारण भी इसे पादटिप्पणी कहते हैं, फुटनोट कहा जाता है। A footnote is a note at the bottom of a page in a book which provides more detailed information about something that is mentioned on that page.
अग्रे पश्यामः। तत्र सार्थक्यं किं भवति, किमर्थम् अस्माभिः योजनीयं शोधकार्य अथवा शोध पत्र भी जब हम लिखते हैं तो उसका प्रामाणिकता, आज के डेट में स्टैंडर्डाइज जो पब्लिकेशन है, अब आप देखते होंगे यूजीसी विश्वविद्यालय अनुदान आयोग के द्वारा कुछ नियामक निर्धारित किए गए हैं कि इसमें लेख छपने से ही उसकी प्रामाणिकता मानी जाएगी। और आप जानते हैं कि जब शोध कार्य करेंगे आप, तो एक तो आप शोध प्रबंध में फुटनोट डालेंगे, कालांतर में जब आप अध्यापक बनेंगे तो किताब में भी फुटनोट डालेंगे, और जब आप शोध पत्र लिखेंगे, रिसर्च पेपर, तो उसमें भी प्रामाणिकतया फुटनोट होने से ही उस रिसर्च पेपर का महत्व होगा। आजकल इंटरनेशनल जनरल फैक्टर, ये सब बहुत महत्वपूर्ण है नाम शिक्षा जगत में। इसीलिए शोध कार्य को गुणवत्तापूर्ण प्रतिष्ठापित करने के लिए आपको क्या करना होगा, फुटनोट्स का प्रामाणिकता जरूर प्रमाणित करना है। तो देखिए उसमें पहला बिंदु है, शोध विषयस्य मूल संप्रत्ययं सूचयति। पाद टिप्पणी माध्यमेन शोध कार्ये शोध पत्रे च गृहीत प्रसंगस्य परिपूर्णता प्रतीयते। संपादितस्य शोध कार्यस्य वा शोध न्यासस्य पूर्णताभिधानं पाद टिप्पणी द्वारा प्रमाणीक्रियते। उद्धरणस्य प्रामाणिकतां दृढ़यति। शोधार्थिनम् अपेक्षितं तत्त्वं परिशीलयितुम् अभिप्रेरयति। इमे अंशाः तत्र प्रमुखाः भवन्ति। अग्रे वयं गच्छामः, अग्रिम स्लाइड प्रति। अत्र पश्यतु, अत्र अस्माभिः किम् अवधेयं मनसि, कन्सिडरेबल पॉइंट किं भवेत्। पश्यतु, यदा कदापि वयं यदि उद्धरणं शोध प्रबंधे अथवा शोध पत्रे उट्टङ्कयामः चेत् नूनं ग्रंथकर्तुः ग्रंथकर्तॄणां वा नामानि अनुक्रमतया समुल्लेखनीयानि। सिस्टमैटिक वे, तस्य नंबरिंग सिस्टम सिस्टमैटिक वे मध्ये भवेत्। संगृहीतस्य यद् भवद्भिः मिथुनीकृतं, जो आपने संगृहीत किया है, ग्रंथांशस्य अध्यायस्य वा शीर्षकम् उद्धरण चिह्नैः सूचनीयम् इति द्वितीय बिन्दुः अस्माभिः मनसि स्थापनीयम्। संपादकस्य अनुवादकस्य च नामानि क्रमानुसारम् उल्लेखनीयानि। अनुक्रम संख्या या भवति तत् चिह्नितं स्यात्। अनन्तरं प्रभागानाम्, इदानीं तादृशानि पुस्तकानि अपि भवन्ति यस्य नंबर्स ऑफ वॉल्यूम्स भवति। इदानीं संस्कृत साहित्य इतिहासः तत्र उत्तर प्रदेश संस्थानतः प्रकाशितम् अस्ति, तत्र वॉल्यूम्स मध्ये अस्ति। तस्यापि उल्लेखः भवद्भिः नूनं कर्तव्यः। अनन्तरं संदर्भानुगुणं विरामचिह्नानां व्यवहारः करणीयः। कदाचित् वयं विस्मरामः, कदाचित् त्वरया तत्र लिखामः, परन्तु अनवधानवशात् अपि कदाचित् अज्ञानं न भवति, परन्तु अनवधानं यदा भवति नाम कदाचित् किं भवति, तत्र विस्मरामः। तद् भवद्भिः सर्वदा स्मरणीयम्। अनन्तरं प्रकाशकः, प्रकाशस्थानं, प्रकाशनकालश्च उल्लेखनीयः। अनन्तरम् आवश्यक स्थले रोमन संख्या द्वारा अक्षर क्रमानुसारं क ख ग इत्यादि वा पादटिकानां संख्या निर्धारणीया। ये विषय स्पष्ट हो गया नहीं आपको? ये सारी बिंदुओं को
वस्तुतः जम्मू प्रदेशे नेटवर्क समस्या अपि भवति। आतंकवादी क्षेत्र अस्ति खलु, अत्र 4G 5G अपि भवति चेत् अत्र प्रायः नेटवर्क समस्या अस्ति। अतः अस्माकं परिसरः अपि यत् अस्ति तत् वस्तुतः सुदूरे वर्तते, नाम तथा नेटवर्क मध्ये नास्ति, अतः मध्ये मध्ये कट भवति। अतः इमे अंशाः अस्माभिः सर्वथा मनसि स्थापनीयाः। समझ में आ रहा है ना आप लोगों को? राजन झा जी, समझ में आ रहा है? आ रहा है, सभी को आ रहा है। ठीक है। अब देखिए कि आज के डेट में जो है शोध क्षेत्रे MALA मॉडर्न लैंग्वेज एसोसिएशन फॉर्मेटिंग एंड स्टाइल इति प्रसिद्धम् अस्ति। तत्र भवन्तः यदा वर्ड मध्ये गच्छन्ति तदा ज्ञायते। तत्र संदर्भ ग्रंथ सूची प्रस्तुत कर्तुं MAL शैली अपि उपयुक्तं भवति। अनन्तरं द्वितीयं भवति APA नाम अमेरिकन साइकोलॉजिकल एसोसिएशन शैली इति। APA इति रेफरेंस मध्ये यदा गूगल वर्ड मध्ये गच्छन्ति तदा APA अपि फॉर्मेट आगच्छति। अनन्तरं तृतीयं भवति चिकागो निर्देशिका इति, चिकागो मैनुअल इति उच्यते। एतत् वस्तुतः इदानीम् आधुनिक काले शोध क्षेत्रे पादटिप्पणी निर्माण क्रमे अंतरराष्ट्रीय विधयः प्रचलिताः वर्तन्ते। निम्नलिखित अंतरराष्ट्रीय विधयः किमस्ति प्रचलिताः वर्तन्ते। तत्र किं वैशिष्ट्यं भवति तद्वयं यदा अहं टङ्कनं कृत्वा प्रायोगिकतया प्रदर्शयामि तदा ज्ञातुं प्रभवन्ति भवन्तः। अग्रे किञ्चित् पश्यामः। तदेव तस्यैव उल्लेखः अत्र कृतः वर्तते। तत्र देयर मेन 3 मेन स्टाइल ऑफ फुटनोट्स इति APA अमेरिकन साइकोलॉजिकल एसोसिएशन द्वारा, MLA मॉडर्न लैंग्वेज एसोसिएशन द्वारा एंड चिकागो मैनुअल इति रिसर्च पेपर इन नोट्स एग्जांपल्स इति तत् अहं ददामि। ए फुटनोट इज एट द बॉटम ऑफ द पेज इति भवति। अनन्तरं एन इन नोट बिलोंग्स एट द एंड ऑफ पेपर बुक और चैप्टर इति, नाम पुस्तकस्य पृष्ठस्य अन्ते अनन्तरं तस्मिन् पत्रे नाम तस्मिन् पृष्ठे इति। अतः एवं प्रारूपं भवति। अनन्तरम् अत्र APA प्रकाराः यद् भवन्ति तदपि त्रिविधं भवन्ति। कंटेंट फुटनोट्स इति विषय पाद टिप्पणी इति उच्यते। अनन्तरं द्वितीयं भवति कॉपीराइट फुटनोट्स इति। वयं यदा मातृकायाः संपादनं कुर्मः मैन्युस्क्रिप्ट्स तस्यापि कॉपीराइट भवति, मुद्रण अधिकारः इति उच्यते। तद्वत् एव यदा वयं यूट्यूब अनन्तरं तत् रेफरेंस विकिपीडिया रेफरेंस यदि यूज कुर्मः शोध प्रबन्धे तत् कॉपीराइट अस्माभिः नूनं ज्ञातव्यं भवति। न चेत् किं भवति, स च शोध प्रबन्धः किं भवति, निरस्तः भवति। इदानीं पहले नाम साहित्य चौर्यं यद् भवति तदपि अस्माभिः तत्र अवधेयम् इति UGC द्वारा तत्र निर्देशः नियमावली प्रदर्शिता वर्तते। अतः सावधानेन अस्माभिः प्रयोगः करणीयः कॉपीराइट फुटनोट्स इत्यस्य। मुद्रण अधिकारस्य नाम मुद्रण अधिकार फुटनोट्स यदा दीयते, मुद्रण अधिकारी फुटनोट्स तस्मिन् विषये सावधानेन तस्य प्रामाणिकतां वीक्ष्य एव अस्माभिः करणीयम्। कंटेंट फुटनोट्स मध्ये यद् भवति तत् कंटेंट फुटनोट्स किं भवति इति यदा अहं टङ्कनं करोमि तदा ज्ञातुं प्रभवन्ति भवन्तः। इदानीमेव अहं टङ्कनं कृत्वा प्रदर्शयामि। अनन्तरम् अत्र कथम् अस्माभिः यूट्यूब मध्ये अपि
द्रष्टुं शक्यते। पादटिप्पणी निर्माणस्य क्रमः कथं भवति इति यूट्यूब मध्ये अपि अस्माभिः कथं द्रष्टुं शक्यते, तद् यूट्यूब लिंक अपि अत्र अस्ति, एकवारम् अहं प्रदर्शयामि। लास्ट मध्ये प्रदर्शयामि। अनन्तरम् उद्धरणम्, इदानीम् उदाहरणम्, उदाहरणं नाम यत्र पश्यतु, कश्चन पठतु, तत्रत्यः एव छात्रः। राजन्, भवान् पठतु, किं लिखितमस्ति? अन्यः पठितुं न शक्नोति, सः म्यूट् अस्ति। ते पठितुं न शक्नुवन्ति। न अस्तु, पश्यतु, यत् सरनेम भवति, यथा मदन कुमार झा इति, तर्हि झा इति मदन कुमार, अतः सरनेम प्रथमम् अस्माभिः लेखनीयं, ततः परं कौमा इति स्थापनीयम्। तद्वदेव रामविलास शर्मा कौमा, रामविलास कौमा, भारत का प्राचीन भाषा परिवार और हिंदी कौमा, भाग एवं डैश 3 कौमा, दिल्ली कौमा, राजकमल प्रकाशन प्रथम संस्करण कौमा 1981 कौमा, पृष्ठ .86 इति। इयं शैली अपि प्रसिद्धा शैली अस्ति। अनन्तरं जब हम उसी पुस्तक से दोबारा उद्धरण देते हैं तो वहीं हम लिख सकते हैं, पृष्ठ संख्या केवल परिवर्तित होता है। तत्रैव इति आंग्ल संस्कृत भाषायां लिखामः चेत् तत्रैव इति। एतत्तु भवति पुस्तकस्य उद्धरणस्य उदाहरणं। यदा वयं पत्रिकाः, शोधपत्रिकाः भवन्ति, ततः यदि उद्धरणं स्वीकुर्मः, पादटिप्पणीं स्वीकुर्मः, तर्हि तत्र कथं लेखनीयम् इति तदपि अत्र दर्शितम् अस्ति। सिद्धार्थ कौमा, सुशील कौमा 1955 जनवरी 2010, अनन्तरं कौमा वर्षः 2010, अनन्तरं किताबों की दुनिया, पुस्तकस्य नाम नया ज्ञानोदय इति एवं तत्र उल्लेखनीयम् अस्माभिः। अनन्तरं यदि वयं इंटरनेट तः स्वीकुर्मः तर्हि कथं तस्य उल्लेखः करणीयः, अथवा पश्यतु अत्र गुलजार.जनवरी 2010 ब्रैकेट मध्ये साहिर और जादू नया ज्ञानोदय इति। अनन्तरं तत्र एकं लिंक दत्तवान् आसम् अहं, मध्ये तत् दर्शयामि। इंटरनेट मध्ये यत् सामग्र्यः ये सामग्र्यः भवन्ति, यथा संस्कृत विकिपीडिया, इदानीं विकिपीडिया माध्यमेन अथवा शोधगंगा अथवा शोधगंगोत्री, एतत् सर्वं भवन्तः गवर्नमेंट साइट्स अपि सन्ति, ततः अपि भवन्तः स्वीकर्तुं शक्नुवन्ति, तत्रापि भवन्तः द्रष्टुं शक्नुवन्ति। अतः तत्र इदानीं पश्यतु, कथक उदाहरणं स्वीकृतवान्, विकिपीडियायाः एक मुक्त ज्ञानकोशः इति, तस्य उल्लेखः कथं करणीयः, एवं प्रकारेण तस्य उल्लेखः कर्तुं शक्यते। अन्यत् अपि दर्शयामि। तत्र एकवारम् अहं वर्ड मध्ये गच्छामि। एक निमिष। एक मिनट। अर्थ दिया होता है, नोट या एंड नोट कहा जाता है। आइए देखते हैं इसे कैसे इंसर्ट किया जाता है। फुट नोट और एंड नोट से आप अपने फाइल में लिखे गए किसी भी शब्द का मतलब
उसी पेज पर नीचे या फिर फाइल के एंड में लिख सकते हैं। इससे ये फायदा होगा कि जब आप अपनी फाइल किसी को मेल करेंगे या किसी दूसरे व्यक्ति को पढ़ने के लिए देंगे तो वो उस शब्द का मतलब नीचे पढ़ सकता है, या फिर जब वो उस शब्द पर माउस का एरो लेकर जाएगा तो उसे उस शब्द का मतलब लिखा हुआ दिख जाएगा। चलिए पहले हम फुटनोट इंसर्ट करना बता देते हैं। यहाँ इस पेज पर कुछ टेक्स्ट लिखा हुआ है। अब मान लीजिए यहाँ पर पीसी जो लिखा हुआ है, हमको इसका मतलब समझाना है। इसके लिए फुटनोट इंसर्ट करना है, तो उसके लिए पीसी जहां लिखा है उसके आगे क्लिक करें, या फिर आप इसे सिलेक्ट भी कर सकते हैं। अब रेफरेंस टैब में जाकर इंसर्ट फुटनोट पर क्लिक करें। ये देखिए हम पेज के एंड में आ गए हैं। यहाँ पर 1 लिखा हुआ है। अब हम यहाँ पर पीसी का मतलब लिख देते हैं। ये हमने मीनिंग लिख दिया। अब हम वापस डॉक्यूमेंट में ऊपर की तरफ चलते हैं। ये देखिए यहाँ पर पीसी के आगे भी 1 लिखा हुआ आ गया है। अब हम चाहें तो पेज के एंड में जाकर इसका मीनिंग देख सकते हैं कि यहाँ पर, या फिर जब भी हम माउस का एरो इस पर ले जाएंगे तो इसका मतलब एक छोटे से बॉक्स में लिखा हुआ दिखाई देगा। ये यहाँ आप देख सकते हैं, इसमें लिखा हुआ है पर्सनल कंप्यूटर। अब हम इसको डिलीट कर देते हैं। डिलीट करने के लिए इसके आगे माउस से क्लिक करेंगे और फिर कीबोर्ड पर डिलीट की दबा देंगे। ये यहाँ से भी डिलीट हो जाएगा और नीचे फुटनोट से भी डिलीट हो जाएगा। देखिए अब यहाँ पर भी वो नजर नहीं आ रहा है। ये तो हमने अभी आपको फुटनोट के बारे में बताया। अब हम आपको एंड नोट के बारे में बता देते हैं, पर पहले हम फुटनोट और एंड नोट में क्या अंतर है ये आपको बता देते हैं। जैसे कि अभी हमने देखा, फुटनोट का उपयोग पेज के आखिर में शब्दों का मतलब लिखने के लिए किया जाता है, जबकि एंड नोट का उपयोग फाइल के लास्ट में, यानी हमारा जितना भी टेक्स्ट फाइल में लिखा हुआ है वो जहां पर खत्म हो रहा हो जस्ट उसके नीचे शब्दों का मतलब लिखने के लिए किया जाता है। चलिए हम आपको एंड नोट इंसर्ट बता देते हैं। एंड नोट इंसर्ट करने के लिए भी के आगे क्लिक करें या फिर उसे सिलेक्ट कर लें। हम पीसी के आगे ही क्लिक कर रहे हैं। अब रेफरेंस टैब में जाकर इंसर्ट एंड नोट पर क्लिक करेंगे। ये देखिए हम जहां पर भी हमारा पूरा टेक्स्ट खत्म हुआ है उसके नीचे आ गए हैं। ये यहाँ पर 1 लिखा हुआ आ गया है। यहाँ पर हम पीसी का मतलब लिख देंगे। ये देखिए यहाँ पर पीसी के आगे 1 लिखा हुआ आ गया है, और जब हम माउस यहाँ पर ले जाते हैं तो छोटे से बॉक्स में उसका मीनिंग पर्सनल कंप्यूटर लिखा हुआ दिख जाता है। और जैसा कि आपने यहाँ पर देखा कि जब हमने फुटनोट डाला था तो वो इसी पेज पर यहाँ नीचे पीसी का मतलब लिखा हुआ आया था, पर अब जब हमने एंड नोट डाला है तो वो पूरा डॉक्यूमेंट खत्म होने के बाद, यानी पूरा टेक्स्ट खत्म होने के बाद एंड में आया है। अगर आपको एंड नोट को भी डिलीट करना हो तो इसे भी आप फुटनोट की तरह डिलीट कर सकते हैं। ज्ञातवन्तः खलु? एवमेवं ज्ञातवन्तः। इदानीं किं भवति, सैद्धान्तिकतया वयं तु जानीमः, परन्तु पश्यतु इदानीं टेक्निकल प्रॉब्लम कथं भवति। अहमपि इदानीं टेक्निकल रूपेण प्रदर्शयामि। यदि वयं न जानीमः चेत् स्वयं टङ्कनं कर्तुं न शक्नुमः। अन्येभ्यः टङ्ककेभ्यः दद्मः।
यदि स्वयं जानीमः चेत् स्वस्य कंप्यूटर अतः भवतां शब्दगत दोषाः न भवन्ति। अन्येभ्यः यदा दद्मः तदा कदाचित् सः संस्कृतं न जानाति, अतः सः बहु दोषान् करोति। अतः वयं यदा कुर्मः सर्वम् आत्मवशं सुखं सर्वं परवत्सं दुःखम् इति। अतः यदा स्वयं जानीमः तदा स्वयमेव टङ्कयितुं शक्नुमः, तस्य रेफरेन्स् नम्बर् अपि दत्तुं शक्नुमः। तत् ज्ञानम् अस्माकं परम् आवश्यकं भवति। देवनागरी मध्ये टङ्कनं यदा अहं विद्यावारिधिं कृतवान् तिरुपतौ, तदा स्वस्य शोधप्रबन्धस्य टङ्कनं प्रतिदिनं 5 पृष्ठात्मकं स्वयमेव कृतवान्। अन्ते 300 पेज यदा अभवत् तदा ज्ञातवान् ओहो 300 पेज टङ्कितवान् इति। अतः एतादृशं कौशलं संस्कृतज्ञानां संस्कृत अध्यापकानां संस्कृत शोध छात्राणां अपि न भविष्यति। अतः धनं तु न भवति संस्कृतज्ञानां संस्कृत छात्राणाम् अपि अधिकं। तथा इंजीनियरिंग ये कुर्वन्ति तथा तेषां शब्दे यथा धनं भवति तथा संस्कृत छात्राणां न भवति। अतः तदपि रक्षितं भवति, ज्ञानम् अपि वर्धितं भवति, अनन्तरं सौकर्यम् अपि भवति। यदा कदापि समय सीमा न भवति, पराश्रित भवन्तः न भविष्यन्ति। एतत् सर्वम् एते इमे लाभाः भवतां भवन्ति इति। अनन्तरं किं भवति, भवत्सु धैर्यम् आगच्छति। यतोहि यदा वयं जानीमः तदा अस्माकं धैर्यम् आगच्छति, अस्माकं दुर्बलता न भवति। दुर्बलतायाः कारणं किं, ज्ञानस्य अभावः इति। यदा ज्ञानं भवति तदा दुर्बलता न भवति। अतः एतत् सर्वं नूनम् अस्माभिः ज्ञातव्यमेव। इतोपि एकं दर्शयामि, तत्र वर्ड मध्ये एव टङ्कनं कृत्वा दर्शयामि। एकनिमिष एकक्षणम्। इदानीं पश्यन्तु, अत्र एकम् उदाहरणम् अस्ति। कथं फुटनोट इति अस्माभिः स्वल्प अक्षरस्य कथम् अस्माभिः उल्लेखः करणीयः। अत्र उदाहरणं पश्यन्तु, एकम् उदाहरणं दत्तवान्। यहाँ साहित्य शास्त्रियों ने शास्त्रों के ज्ञान को काव्यांग कहा है, काव्यांग कहा है। अब इसका फुटनोट हम जब दिए हैं तो वामन काव्य अलंकार सूत्र 131 लोको विद्या प्रकीर्णम च काव्यांगानि इति। तो हम क्या करेंगे, कभी कभी हम जब परिभाषा देते हैं, मान लीजिए हम रिसर्च की परिभाषा देते हैं, सत्यान्वेषणम नाम ही अनुसंधानम, फैक्ट फाइंडिंग इज रिसर्च। तो फैक्ट फाइंडिंग रिसर्च जब हम करेंगे तो हम वहां संस्कृत में दे देंगे, उसी का जब हम इंग्लिश देंगे तो यहाँ भी कोट जो है उसका जो उक्ति है उसको हम यहाँ ला सकते हैं। दूसरा एक उदाहरण आपको देता हूं, जैसे नस शब्दो अम्भो भारो शब्दो नस शब्दः इति न तद्वाच्यं, न स न्यायः,
न सा कला। जायते यत्र काव्यांगम अहो भारः महान् कवेः इति। इदानीम् अत्र अहं रेफरेन्स् न दत्तवान्, टिप्पणीम् अत्र न दत्तवान्। तर्हि किं कृतवान्? तस्मिन् पृष्ठे एव दत्तवान्, यस्मिन् पृष्ठे अधः गत्वा अहं दत्तवान्। यदि चिन्तयतु प्रथमाध्यायः 20 पृष्ठात्मकः अस्ति, तर्हि अन्ते यदि वयं फुट्नोट्स् दद्मः, केचन किं कुर्वन्ति, अथर्ववेदः इति चिन्तयतु, उदाहरणं प्रयच्छन्ति, सर्वत्र अथर्ववेदः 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 इति सा शैली सर्वथापि अनुपयुक्ता भवति, कदापि अंगीकार्या न भवति, यतोहि दोषपूर्णा भवति सा शैली। इदानीं रिसर्च फील्ड मध्ये तत्र किं लेखनीयं तत्रैव इति, ततः संख्या, अध्यायः, मन्त्रस्य संख्या इति अस्माभिः उट्टङ्कनीयम्। इदानीं तस्य उदाहरणम् अत्र प्रदर्शयामि। अस्य श्लोकस्य भामः काव्यालङ्कार 193 तत्रैव इति संस्कृते यदि लिखामः चेत् तत्रैव, अनन्तरम् आङ्ग्ले यद् लिखामः तद् भिन्न पदावली भवति, अनन्तरं कोमा 5-4 इति। इदानीम् एकवारं प्रायोगिकमपि भवन्तम् अहं बोधयामि। इदानीं पश्यतु, एतद् अहं डिलीट कृतवान्, एतत् फुट्नोट डिलीट कृतवान्, अधः अपि यत् फुट्नोट अस्ति तत् डिलीट कृतवान्। अस्माभिः अत्र रोमन संख्या द्वारा अपि उल्लेखः कर्तुं शक्यते, 1-2 क्रमः अनन्तरम् अथवा रोमन संख्या क्रमः। तर्हि इदानीम् अत्र कर्सर अहम् आनीतवान्, माउस् कर्सर अत्र रेफरेन्स् मध्ये गतवान्, अत्र AB इन्सर्ट् फुट्नोट इति, अत्र अहं 1 इति आगतम्। इदानीम् अत्रैव यदा गच्छामः तदा एतद् भिन्नतया अपि भवति। अत्र किं भवति, एतत् सर्वं भवन्तः अवलोकयन्तु, नंबरिंग पश्यतु, नंबरिंग मध्ये ABC अपि भवति, रोमन संख्या 1 2 3 अपि भवति, अनन्तरं क ख ग घ इति अपि भवति, एवं 1 2 3 अपि भवति, 1 2 3 इति अपि भवति। एतत् सर्वं भवन्तः इतः तत्र कर्तुं शक्नुवन्ति। अनन्तरम् अत्र किं भवति, कन्वर्ट् अपि सिस्टम् भवति, अप्लाई चेंज डॉक्युमेंट मध्ये गत्वा अप्लाई करणीयं भवति, अनुप्रयोगः करणीयः, अनन्तरं सेलेक्शन, अनन्तरम् अत्र भवन्तः एकवारं सर्वम् उद्घाटयन्ति चेत् भवतां ज्ञानं भविष्यति। नाम कथम्, अनन्तरं सिम्बॉलिंग सिस्टम, सिम्बॉल किं दातव्यं भवति, एतत् सर्वं ज्ञानं भवन्तः यदा टङ्कनं स्वयं करिष्यन्ति तदा भवन्तः स्वयमेव आत्मानं शिक्षयितुं प्रभवन्ति। यदि पराश्रितं भविष्यन्ति तर्हि भवतां ज्ञानं न भवति, भवन्तः जानन्ति, भवन्तः लिखन्ति, परन्तु स्वयमेव यदा समयः लभ्यते, कदाचित् अस्माकं समयः अपि न भवति, कदाचित् समय अभावात् कारणात् अन्येभ्यः छात्रेभ्यः अपि अस्माभिः दीयते, अरे बेटा थोड़ा इसको टाइप कर देना, तदापि भवति समय अभावात् कारणात्। विशिष्य शोधार्थिनः ये भवन्ति, शोधमार्गदर्शकानाम् अधीने, अध्वदर्शिनाम् अधीने, तेषाम् अधीने अपि छात्राः बहु अधिगमं कुर्वन्ति, अतः एतादृशम् अस्माभिः शिक्षयितुं शक्यते। अनन्तरं पश्यतु, अत्रैव यदा भवन्तः APA स्टाइल अहम् उक्तवान् खलु, अमेरिकन साइकोलॉजिकल स्टाइल इति उच्यते तत्। अतः अनन्तरं नेक्स्ट फुटनोट, अनन्तरम् एतत् सर्वम् अत्र लिखितं भवति। अतः अस्माकं 1 2 3 कथं भाषा अपि परिवर्तयितुं शक्नुवन्ति। एकनिमेषः।
यद्वीर महोदय। हरि ओम। हरि ओम। ध्वनि श्रूयते। स्क्रीन शेयर कुर्वन्तु पुनः। स्क्रीन शेयर करोमि अहम् इदानीं करोमि। स्क्रीन शेयर करोमि। हाँ, इदानीं ज्ञातवन्तः खलु अनया रीत्या अस्माभिः शोध प्रबन्धे शोध न्यासे च अस्माभिः प्रयोगः फुटनोट इत्यस्य कर्तुं शक्यते। अतः एवं कुर्वन्ति चेत् अस्माकं टङ्कनं तदर्थं किं भवति, अस्माभिः देवनागरी टङ्कनं भवतु वा संस्कृत टङ्कनं, हिंदी भाषायां टङ्कनं, आंग्ल भाषायां टङ्कनं नूनं वयं यदि जानीमः तर्हि अस्माकं महान् लाभः भविष्यति इत्येव अहं चिन्तयामि। इदानीं सर्वेषां निद्रापि आगच्छति। प्रायः पंकज कुमार मिश्र महोदयानां जामिता भवति, आचार्याः कदाचित् जामिताम् अनुभवन्ति। अतः यदा जामिता भवति तदा इदानीं सौकर्यम् अस्ति, तत् वीडियो ऑफ करणीयम् इति। अतः एवं भवितुम् अर्हति। अन्यत् एकवारं पुनः तदेव पुनः आरम्भतः एकवारं पश्यन्तु। अन्यत् यदि किमपि सूचनीयं चेत् भवन्तः वदन्तु। प्रायः फुटनोट्स् मध्ये एतावदेव भवन्तः इतोपि एकवारम् अन्यत् अपि एकवारं ज्ञापयामि। एकनिमेषः। अत्र एवं क्रमः आसीत्। इदानीं पर्यन्तं यद् अहं बोधितवान् अथवा भवन्तं ज्ञापितवान् तत् इत्थम् आसीत् क्रमः। अनन्तरं पुनः अत्र तस्य पदस्य अर्थः व्युत्पत्तिः इति दर्शितः आसीत्। टिप् धातु लुट् प्राप्ते निपि स्त्री प्रत्यये कृते तत्सर्वम् अहं दर्शितवान्। अनन्तरं हिंदी भाषायामपि अत्र लिखितवान् आसम्। तत्र आङ्ग्ल भाषायामपि उट्टङ्कितम् अस्ति। अतः शोधार्थिनः विशिष्य तस्मिन् विषये अवधानं दद्युः। अनन्तरं सार्थक्यस्य विषये किमर्थं रिलिवेन्स् अस्ति, किमर्थम् अस्माभिः पादटिप्पणीनां निर्माणं करणीयं, तदर्थम् अत्र सूचितम् अस्ति। तेन मूलार्थम् अस्माभिः ज्ञायते। अनन्तरं पाठमाध्यमेन शोधकार्ये शोधपत्रे च गृहीत प्रसङ्गस्य परिपूर्णता प्रतीयते। संपादितस्य शोधकार्यस्य वा शोधन्यासस्य पूर्णता विधानं पादटिप्पणी द्वारा एव भवितुम् अर्हति। तत् प्रमाणीक्रियते अस्माभिः। अनन्तरम् उद्धरणस्य प्रामाणिकतां दृढयति पादटिप्पणी। अनन्तरं शोधार्थिनाम् अपेक्षितं तत्त्वं परिशीलयितुम् अभिप्रेरयति च। अनन्तरम् अपरं पुनः अत्र एतत् सर्वं भवन्तः अपि जानन्ति। ग्रन्थकर्तुः कर्तॄणां वा नामानि अनुक्रमतया समुल्लेखनीयानि। संगृहीतस्य ग्रन्थांशस्य अध्यायस्य वा शीर्षकम् उद्धरणचिह्नैः सूचनीयम्। अनन्तरं सम्पादकस्य अनुवादकस्य च नामानि क्रमानुसारेण लेखनीयानि। अनुक्रम चिह्नितः स्यात्। अनन्तरं वाल्यूम्स् यदि सूचनीयम् अस्माभिः। अनन्तरं सन्दर्भानुगुणं विरामचिह्नानां प्रयोगः अस्माभिः करणीयः। अनन्तरं प्रकाशकः, प्रकाशनस्थान, अनन्तरं प्रकाशनकालश्च महत्वपूर्णः भवति, तदपि अस्माभिः उल्लेखनीयः। आवश्यक स्थले रोमन संख्या द्वारा अक्षर क्रमानुसारं क ख इत्यादिभ्यः पादटीकानां संख्या निर्धारणीया। तदपि अहं भवतां कृते वर्ड मध्ये बोधितवान्। तत् कथं कर्तुं शक्नुवन्ति। अतः अग्रे पुनः गच्छामि। तत्र के बिन्दवः अस्माभिः मनसि स्थापनीयाः। संबद्ध पृष्ठ की पाठ टिप्पणी द्वारा उसी पृष्ठ पर हो तो पाठकीय सुविधा होती है। तेन कदाचित बहु सौविध्यम भवति। पाद टिप्पणी का संख्याक उद्धरण के अंत में थोड़ा ऊपर अंकित किया जाता है। प्रत्येक पाद टिप्पणी के बाद पूर्ण विराम का प्रयोग किया जाना चाहिए।
किसी एक ही ग्रंथ से एक ही पृष्ठ पर दोबारा उद्धरण आने पर पाद टिप्पणी में ये सर्वम हम बोधितवान, उद्धरण की भाषा व प्रबंध की भाषा के साथ संगत होना चाहिए। यदि संस्कृत का उद्धरण है तो ये जो हो न्याय होगा, शोध के साथ, विवेक पर निर्भर करता है, उसके विवेक पे ही निर्भर करता है, क्योंकि जो शोधार्थी होता है उसका अपना विवेक क्या है। उद्धरण यदि अंग्रेजी से अनुदित हो तो पाद टिप्पणी में उसका मूल अंग्रेजी पाठ ग्रंथ के नाम के साथ दिया जाना बेहतर होता है। ये सब ध्यान में रखने योग्य बातें हैं कि आप जब शोध कार्य करेंगे भविष्य में तो अवश्य ध्यान देंगे, ऐसा मैं आशा करता हूं। अनंतरम सांप्रतिक समाजे आधुनिक काले शोध क्षेत्रे पाद टिप्पणी निर्माण क्रमे निम्नलिखितः अंतरराष्ट्रीय विधयः प्रचलिताः वर्तन्ते। तत्र एवं अहं दर्शितवान् MALA इति मॉडर्न लैंग्वेज एसोसिएशन यत् मैनुअल भवति, गाइड निर्देशिका। अनन्तरं द्वितीयं भवति APA इति अमेरिकन साइकोलॉजिकल एसोसिएशन इति द्वारा फॉर्मेटिंग एंड स्टाइल गाइड इति भवति। तत्र गूगल मध्ये भवन्तः गच्छन्ति चेत् सम्पूर्णतया तस्य विवरणं समुपलभ्यते। अनन्तरं चिकागो निर्देशिका इति, अनन्तरं तस्यैव आङ्ग्लभाषायाम् अत्र उल्लेखः कृतः वर्तते। पुनः विषयपाद टिप्पणी APA स्टाइल इति द्विधा विभज्यते, कंटेंट फुटनोट्स अनन्तरं कॉपीराइट फुटनोट्स इति। तस्य उदाहरणं कथं भवति, तस्यापि फेयर यूज कृते कथं करणीयम् इत्यपि निर्देशः अस्माभिः अनुपालनीयः। अनन्तरं यद्भवति अनुप्रयोगः, तस्य प्रयोगः कथं कर्तुं शक्यते साक्षात् अहं दर्शितवान्। अतः एवं रीत्या भवन्तः Ctrl+Alt+D इत्यस्य प्रयोगं कृत्वा एतत् सर्वं यूज कर्तुं शक्नुवन्ति एंड नोट कृते। अनन्तरं तत्र एतत् लघु कीबोर्ड अपि अत्र दत्तम् अस्ति, कथं तस्य प्रयोगः भवितुं। यूट्यूब द्वारा अपि अहं यत्नं कृतवान्, भवतां स्पष्टता कथं भवेत् अस्मिन् विषये, प्रायोगिकतया भवन्तः कथं निपुणाः भवेयुः तदपि दर्शितवान्। अग्रे अत्र उदाहरणपुरःसरम् अत्र दर्शितवान् कथं तस्य क्रमः स्यात् इति। अनन्तरं लास्ट मध्ये सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवं भवतु इत्यदेव शुभकामना। एतादृशम् अवसरं कल्पितवद्भ्यः विश्वविद्यालयस्य कुलपतिवर्येभ्यः अस्माकं अस्य कार्यक्रमस्य संचालकेभ्यः संयोजकेभ्यश्च व्याकरणशास्त्र आवारपारिणेभ्यः अनन्तरं तंत्रशास्त्रे च नाम आधुनिक तंत्रशास्त्रे च निपुणेभ्यः यद्वीर स्वरूप महोदयेभ्यश्च वस्तुतः कार्तज्ञं विनिवेदयामि। यतोहि अनेन व्याजेन अहमपि मम क्षेत्रं भवति, मम मातृभूमिः भवति, तस्य अपि तत्र उच्यते खलु जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। अतः तत्रैव अहमपि जन्म प्राप्तवान्। अतः तादृश कामेश्वर सिंह संस्कृत विश्वविद्यालये अयं नवयुवानः अपि अस्ति महोदयः, छात्र वत्सलः अपि अस्ति, कर्मणि कुशलः अपि अस्ति। तत् एतत् सर्वम् एतेषु वर्तते महोदयेषु। अतः भगवतीं वैष्णवीं भगवन्तं जगन्नाथं लोकनाथं प्रार्थयामि यत् भवतां तादृशः प्रकल्पः स्यात् येन भवन्तम् उत्तरोत्तरम् अभिवृद्धिं प्राप्नुयुः। भवेत् तावत् शुभं मंगलम। सर्वेभ्यः शोधछात्रेभ्यः अशेषाः शुभकामनाः। अतः गम्यतां पुनर्दर्शनाय इति उच्यते। गुड बाय टू मीट अगेन, पुनः मिलामः कदाचित् भविष्ये। अतः संयोजकेभ्यः साधुवादाः। किं यदुवीर महोदय स्थापयामि वा? कदाचित् मध्ये किंचित् काचित् समस्या अपि समागता आसीत्, यतोहि प्रातः काले समस्या आसीत्, परन्तु कथंचिदपि भवतां श्रमेण अद्य अनन्तरम् अस्माकं सहयोगिनी रूपेण आसन् अस्माकं संज्ञानक अध्यापकाः अखिल महोदयाः, तेभ्यः अपि साधुवादाः। एवं महान्ताः धन्यवादाः। आदौ भवतां सर्वेषां कृते अत्र निवेदयामि, वस्तुतः अस्माकं कक्षा यदा आरभ्यते तदा अवश्यं मंगलाचरणेन कक्षा समारब्धा भवति, किंतु प्रातः एव अस्माभिः मंगलाचरणम् आचरितम् इति कृत्वा आचार्येण च मंगलाचरणं विहितमेव।
किंच आचार्याः नितान्तं समयबद्धपरिकराः भवन्ति। अतएव यथा एते अत्र कक्षायां प्रविष्टवन्तः साक्षादेव कक्षाम् आरब्धवन्तः, अतः समयपालनम् एते आचार्याः सुतरां कुर्वन्ति इति कृत्वा आदौ अस्माकं यत् कर्तव्यं तेषां परिचयः स्यात् आदौ नाभूत् इति कृत्वा इदानीं परिचयः दीयते। एते आचार्याः मदन कुमार झा महाभागः अस्माकं मार्गदर्शकाः मदीयाः अग्रजकल्पाः भवन्ति। यतोहि तिरुपति विद्यापीठे एतेषां मार्गदर्शने एव अहम् अध्ययनम् अकारशम्। किंच आचार्याणां शिक्षाशास्त्रे महती गतिरस्ति। आचार्याः व्याकरणम् अधीत्य तदनन्तरं शिक्षाशास्त्रे अध्यापयितुं रुचि आसीत् इति कृत्वा तत्र एते गताः। अधुना केंद्रीय संस्कृत विश्वविद्यालयस्य रणवीर परिसरे जम्मू प्रदेशे शिक्षाशास्त्र विभागे सहायकाचार्यत्वेन कार्यं विदधानाः सन्ति। एते आचार्याः अत्र आगत्य अस्माकं छात्रान् उद्दिश्य उद्बोधितवन्तः। अतः आचार्येभ्यः भूयो भूयो धन्यवादान् अहं व्याहरामि। किंच अन्ये छात्राः प्रातः कक्षा भवति किंतु सायं एते सर्वेपि शोधार्थिनः अत्र आगताः। प्रायः सर्वे अत्र आगच्छन्ति। संख्या अस्माकं तु 10,100 अस्ति, तथापि अत्र 90 पर्यन्तं छात्राः अवश्यं संयुक्ताः भवन्ति आचार्याणां कक्षायाम्। अद्य तथैव 90 छात्राः प्रायः अत्र सम्बद्धाः अभूवन्। अतः तेषां सर्वेषां छात्राणां कृते अपि धन्यवादाः। इयं कक्षा इदानीम् अत्रैव विरमति। वयं पुनः श्वः पुनरेकवारं प्रातः 9 वादने मिलामः। एकं वाक्यं वदामि। न रत्नम् अन्विष्यते मृगयते हि तत्। वस्तुतः भवतां तादृशं कौशलम् अस्ति। वस्तुतः अस्माकं गुरवः कथयन्ति स्म, छात्राः कल्पवृक्षाः भवन्ति, कल्पवृक्ष सदृशाः अस्माकम् आचार्याः कथयन्ति स्म। रामानुज देवनाथन महोदयाः वस्तुतः आचार्यः पूर्वरूपम् अन्तेवासी उत्तररूपम् इति उच्यते। अतः तादृशाः आचार्याः कामेश्वर सिंह दरभंगा विश्वविद्यालये सन्ति इत्येव प्रमोदः। तेन अस्माकं गोत्रं नो वर्धन्ताम् इत्येव भगवतीं प्रार्थयामि। इमे सर्वेपि छात्राः, एते सर्वेपि छात्राः न केवलं शोधकार्यं कुर्युः, अपि तु आगामी काले प्राप्तजीवको भूत्वा संस्कृत सेवार्थं संस्कृत माध्यमेन पाठयितुं विश्वविद्यालयस्य प्रतिष्ठां वर्धयेयुः इति भगवतीं वैष्णवीं। तत्र भगवती अपि भगवती क्षेत्रं भवति वस्तुतः मिथिला। अतः मिथिला नगरी भगवती क्षेत्रं। तत्र माहेश्वरी मध्ये तत्र भगवती काली अपि वर्तते। तत्र काल्याः देव्याः मन्दिरं दिव्यं वर्तते। भवन्तः सर्वेपि देवदर्शनार्थं मातुः दर्शनार्थं वैष्णवीं प्रति आगच्छन्तु इत्येव निवेदयामि। यं यं चिन्तयेते कामं तं तं प्राप्नोति निश्चितं, परमेश्वर्यम् अतुलं प्राप्स्यते भूतले पुमान् इति सर्वेभ्यः छात्रेभ्यः अन्तेवासिभ्यः अशेषाः शुभकामना। जय माताजी, जय जगन्नाथ। जय जगन्नाथ। अत्रैव विरमामि। सर्वेभ्यो धन्यवादाः।